संस्कृतभारत्याः क्षेत्र अध्यक्षः श्री महामहोपाध्याय दोर्बलप्रभाकर महोदयः अस्माकं मार्गदर्शनं करोति। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवण त्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। या सत्संस्कृति संप्रदाय जननी या सर्वविद्या प्रसू या देशस्य जनस्य सर्ववचसाञ्च ऐक्यप्रदानोद्यता या वेदोपनिषत्पुराणचय सत्काव्यश्रिया राजते सा भाषा द्युसदां सदा विजयताम् आचन्द्रतारारुणम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम् वन्दे भारतमातरम्। स्वधाम्ना काण्डेन प्रतिहततमस्काण्डमनिशम् सुधा सद्र्यक्दृग्भ्याम् अनितविनयिच्छात्रनिकरम् मुधा कुर्वत् श्रेष्ठ प्रतिभटवचो हेतुरहितं निधायान्तर्वन्दे हयवदनरूपं हृदि गुरो। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। यः परमात्मा अस्माकं सकलविध बुद्धिः प्रेरयति सर्वाणि इन्द्रियाणि प्रवर्तयति तस्य परमात्मनः श्रेष्ठं तेजः ध्यायन्तः वयं सर्वेपि अत्र दिनद्वय संस्कृतसम्मेलनम् अनुभवामः। सम्मेलनं कुर्मः अन्यः विषयः, सम्मेलनम् अनुभवामः इति विषयः अन्यः। वयं सर्वेपि सम्मेलनं न कुर्मः, परेषां सर्वेषामपि मेलनं सम्मेलनम्। अनुभवः इत्युक्ते सर्वेपि अनुभवं कुर्मः, सम्यक् मेलनम् अनुभवामः। मम अनुभवः उत्तममेलनं, भवतां सर्वेषां दर्शनम् आनन्दाय। मेलनं किमर्थं? मेलनं सर्वदापि भवति। ग्रामे मिलामः, मार्गे मिलामः, सर्वत्रापि मेलनं भवत्येव। मनुष्याः पश्यामः, पशवः पश्यामः, एवं पक्षिणः पश्यामः, प्रकृतिं पश्यामः, किन्तु सर्वत्र एकम् अनुभवं कुर्मः तर्हि विश्वं सर्वम् अस्माकम् एक साधनस्थानं भवति। अतः
साधनस्थानं यद्भवति तत् सम्मेलनं। किं साधनस्थानम्? अन्यत्र साधनस्थानं न भवति, गृहमेव साधनस्थानं। गृहं साधनस्थानं न भवति तर्हि शतधा वयं किमपि कुर्मः, शिरस्फोटयामः अथवा ललाटं स्फोटयामः, किमपि कुर्मः, किमपि न भवति। यदि साधनस्थानं वयम् अनुभवामः तथा प्रयत्नः अस्माभिरेव कर्तव्यः, अन्यः न भवति। गृहं यथा इदानीं काले अपवित्रं जातं, गृहे माता पुत्रेण सुखं न प्राप्नोति, पुत्र्या सुखं न प्राप्नोति, केवलं गृहमिति चिन्तनं भवति आधुनिककाले। किन्तु मातुः सुखं नास्ति, पितुः सुखं नास्ति, सोदरस्य सुखं नास्ति, सोदर्याः सुखं नास्ति, परस्परं भाषणमेव न कुर्वन्ति। पुत्र्या सह माता विरुणद्धि, एवं पित्रा सह पुत्री विरुणद्धि, एवं सर्वेपि विरोधमात्रमेव अनुभवन्ति साधारणतया अपवित्रकुटुम्बेषु। वयं सर्वेपि पवित्रकुटुम्बं यदा वयं चिन्तयामः तदा परस्परदर्शनेन आनन्दः, परस्परप्रबोधः, परस्पर आचारदर्शनं, परस्परगौरवं। मातरं वयं न पूजयामः, पितरं न पूजयामः, बन्धून् न पूजयामः, मित्राणि न पूजयामः, अस्मानपि पूजयन्तु इति केवलं चिन्तयामः, कथमस्माकं पूजा भवति। अतः आधुनिककाले एतादृशमहासम्मेलने वयम् इतोपि शतशः जनाः आगच्छेयुः, किन्तु नागताः। किमर्थं नागताः इत्युक्ते एतत् साधनस्थानमिति चिन्तयितुमपि अवकाशः तेषां नास्ति। एतदेकं साधनस्थानमिति कृत्वा ये चिन्तयितुम् अत्र उपस्थिताः ते भवन्तः सर्वेपि एकं गृहमिति चिन्तयित्वा आगतवन्तः। अस्माकं पवित्रं गृहम् एतत् स्थानं। गृहे देवालयः भवति, अत्र वेङ्कटेश्वरस्वामी वर्तते, अत्रापि एका देवता मण्डपः वर्तते, एवं सम्यक् कार्यस्थानं वर्तते, उद्यानवनं वर्तते, एवं परस्परं पूजनं वर्तते, भक्तान् पूजयामः। अत्र माता वर्तते, मातरं पूजयामः, एवम् आगताः अतिथयः भक्ताः ये भवन्ति तान् वयं पूजयामः। एतत् प्राङ्गणं देवालयमिति चिन्तयामः। अयं देवालयः पृथक् वा अस्माकं गृहात् एषः देवालयः पृथक् वा, अस्माकं गृहमेव देवालयो वा इति एकवारम् आलोचनं करणीयम्। तदर्थं वयं देवालये अत्र मिलामः। देवालये पवित्रता भावना वर्तते, गृहगमने अपवित्रता भावना भवेत् वा? अतः गृहं देवालयः किमर्थं न भवति इति चिन्तयितुं वयम् अत्र उपस्थिताः। गृहे मन्दिरं भवति, अस्माकं गृहे इदानीं मन्दिराणि न दृश्यन्ते। चित्रं, देवता चित्रमपि कुत्रचित् न भवति। सुन्दरं गृहमित्युक्ते देवताचित्ररहितं गृहमेव सुन्दरं गृहमिति चिन्तयामः पाश्चात्यव्यामोहेन। तत्र वयम् एकं देवतागृहमस्ति तर्हि तत्र नमस्कारं कुर्मः। एवमेव अस्माकं गृहमपि एकदेवताकुटुम्बं। सम्मेलने वयं किं कुर्मः? एतत् वयं साधयामः। गृहे गृहे यदि वयं साधयामः, अत्र इतः गमनानन्तरम् अहं श्वः भविष्यामि वा न ज्ञायते, अद्यापि भविष्यामि वा न ज्ञायते, इतः परम् एकक्षणानन्तरं भविष्यामि वा न भविष्यामि वा न ज्ञायते। कालः तथा वेगेन चलति। अतः एकवारं वयं यत् वयं स्वीकुर्मः तत् श्रद्धया स्वीकुर्मः। यदि श्रद्धया न शृणुमः तर्हि सर्व प्रारम्भवचनेष्वेव श्रद्धां न कुर्मः, अन्तिमवचनपर्यन्तं श्रद्धा कथं भवति? सम्मेलनेषु अश्रद्धापि भवति। अश्रद्धा न कर्तव्या। एतद् वचनं
पुनः मया लब्धुं न शक्यते, एतत् कार्यं पुनः मया कर्तुं न शक्यते इति भावेन वयं नूतन भावपूर्णाः भवामः। प्रतिक्षणमपि नूतन कार्यचिन्तन रूपेण वयं चिन्तनं कुर्मः। अतः यथा देवालयः प्रथममेव सङ्कल्पं कुर्वन्तु, मम गृहं देवालयं करोमि। देवानां भाषा का भाषा? देवानां भाषा संस्कृतभाषा। अतः मम गृहं देवालयं करोमि इत्युक्ते अहम् एका बालिका अस्मि, मम वचनं केऽपि न शृण्वन्ति, मम भाषितारः मया सह भाषितारः केऽपि न भवन्ति, अतः अहं गृहे भाषणं न करोमि संस्कृतम् इत्युक्ते तद् असंस्कृतगृहं भवति। संस्कृतगृहं कर्तुं वयमेव प्रथमं पदं कुर्मः। तत्र पश्यतु, तस्याः क्लेशः अस्ति, कष्टमस्ति, बहु बाधां प्राप्नोति न प्राप्नोति, किन्तु भवत्याः शरीरं मां वदति, अतः अहं किं करोमि, मम दोषः नास्ति। अतः एवं रीत्या वयं परस्परं चिन्तनं कुर्मः। अन्यः मनसा शृणुयात्, वचसापि शृणुयात्, एवं क्रिययापि शृणुयात्। वयं सावधानमेव स्मः, किन्तु सावधानं न स्मः इति नटनं कुर्मः तर्हि कथं भवति? अतः वयं नटनमपि असावधानं न कुर्मः, नटनमपि सावधानं कुर्मः, श्रवणं सावधानं कुर्मः, एवं आचरणमपि सावधानं कुर्मः, तदेव गृहं भवति। गृहे नटनं कुर्मः वा बहिः नटनं कुर्मः वा? गृहे नटनं न कुर्मः, गृहे अनुभवं कुर्मः। एवमेव अत्र एतत् प्राङ्गणम् एकं गृहमिति चिन्तयन्तु। भवद्गृहमेव आगताः सर्वेपि इति चिन्तयतु। तदा किं भवति? ओ मम गृहे एतावन्तः जनाः आगताः आगमिष्यन्ति, एवं चिन्तनं कृत्वा यदि नागताः आह्वानं वयं कुर्मः। गृहमित्युक्ते किं भवति? सर्वदा अतिथीनाम् आगमनं यत्र क्रियते तदेव गृहम्। गृहमित्युक्ते अस्माकं भोजनार्थं गृहं न, गृहं साधनकेन्द्रं भवति। गृहम् असाधनकेन्द्रमिव इदानीं वयं चिन्तयामः। योग आगच्छन्तु योगसाधनार्थं तत्र आगच्छन्तु इति आह्वयन्ति, अन्यत्र आगच्छन्तु इति आह्वयन्ति, तत्र कुर्मः। अत्र गृहे निरन्तरं दीपः भवेत्। दीपं वयं कृतवन्तः, दीपस्य प्रज्वलन क्रियां कृतवन्तः। सः दीपः अत्र तिष्ठति वा इति आलोचनं कर्तव्यं खलु? सः दीपः कुत्र तिष्ठति इति आलोचनं कृत्वा दीपस्य स्थिरता यथा साधनीया, ज्ञानदीपस्यापि तथा स्थिरता कर्तव्या। प्रदर्शनार्थं दीपः न भवति, एवं ज्ञानमपि प्रदर्शनार्थं न भवति, आचरणार्थम् अस्माकं ज्ञानम्। अतः सर्वेपि वयं यद्यदत्र शिक्षामहे तद्वयं आचरितुं प्रथमतः एव इच्छामः, तर्हि तद् भवति, गृहं भवति। अतः एवं रीत्या सर्वमपि आधुनिककाले अहं चिन्तयामि, विवाहः भवति। विवाहः संस्कारार्थं क्रियते वा असंस्कारार्थं क्रियते वा इति एकवारम् आलोचनं कुर्वन्तु। सर्वत्रापि प्रचारार्थमेव विवाहः। एषः मम पतिः, एषा मम पत्नी, पश्यन्तु पश्यन्तु इति तत्र पश्यन्ति। पत्नीं पत्नीत्वेन न पश्यति, पतिं पतित्वेन न पश्यन्ति, किन्तु पतिवचनं न शृणोमि, पत्नीवचनं न शृणोमि, किन्तु आवयोः पत्नी पतिधर्मः निरन्तरं प्रकाशितः भवतु। कथं भवति? एवमेव पुत्रमहं न पश्यामि, पुत्रीमहं न पश्यामि, पुत्रीं पुत्रीभावेन न पश्यामि, पुत्रं पुत्रभावेन न पश्यामि। गच्छतु गच्छतु गच्छतु, तत्र अत्र स्थानं नास्ति, एतत् साधनस्थानं न, बहिर्गच्छतु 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 इति वयं प्रेरयामः, तर्हि सर्वेपि बहिर्गच्छन्ति, के गृहे तिष्ठन्ति? एतादृशं वातावरणम् इदानीं पाश्चात्यवातावरणं वयं साधितवन्तः। वृद्धानां सर्वेषां कष्टं, वृद्धानां मम कष्टमिति न चिन्तयन्तु, सर्वेषामपि वृद्धानाम् एवमेव कष्टं वर्तते। वयं वृद्धावस्थायां कष्टं न प्राप्नुमः। अस्माकं जीवनं आजीवनं यत्र निवासः भवति तद् अस्माकं जीवनं गृहम् इति एवं चिन्तनं यत्र क्रियते तत् पवित्रं गृहं भवति।
कदा एतस्मात् गृहात् बहिर्गच्छामि इति पुत्री चिन्तयति, पुत्रः चिन्तयति, युवा चिन्तयति, युवती चिन्तयति, बालकाः चिन्तयन्ति। एवं किञ्चित् कालं बलात् प्रेषयामः, रोदनं कृत्वा किञ्चित् कृत्वा गच्छति, अनन्तरम् अहं गृहे न तिष्ठामि इति वदति बालकः। कारणं किम् इत्युक्ते गृहं साधनस्थानं न इत्येवं चिन्तनं कृतवन्तः। अतः एतादृशम् उपायं रचितवन्तः कार्यकर्तारः। अस्माकं एतत् सर्वं गृहम् एककुटुम्बम्। अतः एककुटुम्बभावनया वयं तिष्ठामः। यः यः वेदिकातः वदति तस्यैव वचनं शृणुमः इति न, वेदिकायाः अधः अपि ये कुर्वते सन्ति तेषामपि वचनं शृणुमः। संस्कृतेन वदति वा न वा? संस्कृतेन वदतु इति भीषणं कुर्मः वयमेव। किञ्चित् नटनं, भीषणम् इत्युक्ते किमपि नास्ति। संस्कृतेन वदतु, నాకు కొంచెం భయమని అట్లా వెళ్ళొస్తాను, తెలుగు किमर्थं वदति इत्येवं वयं निरन्तरं साधनास्थानत्वेन चिन्तयित्वा वयमेव प्रबोधं कारयामः। अतः वेदिकाजनानामेव भाषणं कुर्मः इति शृणुमः इति न चिन्तयन्तु। अवेदिकास्थानामपि भाषणं शृणुमः। अवेदिकास्थाः अपि व्यर्थकार्याणि कुर्वन्तः अत्र उपविष्टाः। वेदिकास्थाने एव ये सन्ति ते महाकार्यरताः इति चिन्तनं न कुर्वन्तु। अहं यथा उत्तमकार्यं करोमि तथा एतत् प्रेरणास्थानम् इति कृत्वा अध्ययनं कुर्वन्तु। पूर्वकाले अध्ययनस्थानम् एतदेव, प्रेरणास्थानम् एतदेव, धर्मस्थानम् एतदेव, कर्मस्थानम् एतदेव। यदि अस्माकं गृहं पवित्रं कुर्मः तर्हि भारतदेशः पवित्रः भवति। जगद्गुरुर्भारतः भवतु इति अस्माकं सर्वेषाम् आकाङ्क्षा एका वर्तते। जगद्गुरुः कथं भवति? भारतदेशः जगद्गुरुः अहं न भवतः अहङ्कारः मास्तु। अहं जगद्गुरुः इति अहङ्कारः मास्तु। किन्तु भवान् यद् आचरति, भवान् इति वक्तव्यं वा भवति इति वक्तव्यं वा? अत्र भवति दोषं कृतवान् खलु। भवति अत्र कर्तव्यं वा न कर्तव्यं खलु? वदतु तर्हि, भवान् इति वदतु महोदय इति। भवान् एवं सर्वेपि वयं परस्परम् आलपनं कुर्मः तर्हि निरन्तरं संस्कारं कुर्मः, शब्दस्य संस्कारं कुर्मः। पथे तत्र अधः पश्यति, तत्र किं द्वितीयप्रकरणे भवत् साम्यमस्ति। अत्र पश्यतु किमर्थम् आगतवती? क्रीडार्थम् आगति वा वत्स? क्रीडार्थं नागच्छतु, पश्यतु मां। यः वदति तस्य मुखदर्शनं करोतु वत्से। गृहेपि माता न दृष्ट्वा अहं गच्छामि मातः इति वदति, दूरतः दृष्ट्वा मां पश्यति खलु, अतः वचनं नावश्यकमिति कृत्वा नमस्कारं न कृत्वा बहिर्गच्छति, पुनः नमस्कारं न कृत्वा अन्तरागच्छति। केवलम् एकं व्यवहारस्थानमिव गृहं चिन्तयामः। गृहं व्यवहारस्थानं न, गृहं जीवनस्थानम्। अतः भारतदेशः विश्वगुरुः भवतु इत्युक्ते प्रथमं संस्कृतकार्यकर्तारः वयं स्वगृहं गृहं कार्यकर्तृस्थानं कार्यस्थानं कुर्मः। गृहं यदा कार्यस्थानं भवति विश्वं सर्वं कार्यस्थानं भवति। गृहे रहस्यभाषणमपि संस्कृतेन भवतु। अनिवार्यतायां तेलुगुभाषा विरोधं न कुर्मः, किन्तु यदि वयं परस्परं व्याकरणदोषपरिष्करणं गृहे न कुर्मः, बहिः कुर्मो वा? बालकः नेनु वेल्लिंदी इति वदति बालकः, बालिका नेनु वेळताडु इति किमपि वदति। संस्कुर्मो वा न संस्कुर्मो वा? वदतु समाधानं। संस्कुर्मो वा न संस्कुर्मः? अतः एवं निरन्तरं संस्कृतं यत्र भवति तद् गृहं संस्करणं दातव्यं। पदे संस्करणम्, आचरणे संस्कृतं। वत्से मम किञ्चित् शरीरे अस्वस्थता अस्ति, अतः पूजां अहं पूजां न करोमि, अहं पाठशालां गच्छामि इत्युक्ते तद् गृहं कथं भवति? पूजा क्रियते तर्हि अस्माकं लाभः कोऽपि नास्ति इति अस्माकं गृहे एव नास्तिकं जनं वयं सृजामः। एकं मम तु विश्वासः नास्ति। अम्बा पाठशालां गच्छति, अम्बा देवालये गच्छति, अम्बा अहं न गच्छामि इति विद्यार्थिनः ये सन्ति ते सर्वेपि विद्यार्थिनः गृहे विद्यार्थिनः एव देवता दर्शनं न कुर्वन्ति।
गृहे एव देवालयः भवति, गृहे एव सर्वं भवति, किन्तु गृहे देवनमस्कारः नास्ति। अस्तु, देवता मास्तु, गुरुः वर्तते। प्रथमगुरुः माता, प्रथमगुरुः। प्रथमगुरुं मातरं कोऽपि नमस्करोति वा? माता माता किमपि न जानाति, अज्ञानिनी इति चिन्तयन्ति। वयं चतुरक्षराणि जानीमः, अ ब च ड। तेलुगुभाषायाम् अब्बा चड्डा इत्यर्थः। किन्तु तादृश अब्बा चड्डा इति वयं चिन्तयामः। अधुना एते भवन्तः सर्वेपि, इदानीं वयं सर्वेपि संस्कृतं शिक्षितवन्तः, अ आ इ इत्यादिकं वदामः, किन्तु अबचड इति संस्कारमेव बहिः सर्वत्रापि व्यापयामः। अतः एतादृश दुस्संस्कारं व्यापयितुम् इच्छामः तर्हि मातरं नमस्करोमि, पितरं न नमस्करोमि, मातरं न नमस्करोमि, पितरं न नमस्करोमि, तद् गृहं कथं भवति? मातरं गुरुभावनया न पश्यामः, पितरं वयं ज्ञानिनः अपि न पश्यामः मातरं गुरुम् इति। एवं वयम् अज्ञानिनः अपि वयं न कुर्मः। बहिः नमस्कारकरणेन लाभः कः? अन्तः भवेत् भक्तिः, बहिः प्रदर्शनार्थं भक्तिः न इत्यपि बहवः वदन्ति। बहिः प्रदर्शनार्थं न। अरे बहिः प्रदर्शनं न भवति तर्हि अन्तरपि प्रदर्शनं कथं भवति? मनसि भावः केनापि ज्ञायते वा? इदानीम् अहं भाषणं करोमि, मम मनसि किमस्ति इति एकः वदतु, एकः वदतु। सद्यः उत्तिष्ठतु, वदतु, उच्चैः वदतु। अशक्यम् इति किमर्थम्? एकं वदतु, प्रयत्नं करोतु। एवं धैर्यं गृहे भवति वक्तुम्। अम्बा भवती दुराचारं कृतवती, ताता भवान् दुराचारं कृतवान्, भवान् मां प्रति उक्तवान् सत्यं वदतु इति, भवान् सत्यं न वदति, किमर्थं ताता इति दौहित्रः पौत्रः पृच्छति। तथा प्रश्नः क्वपि क्रियते वा गृहे? एवं चिन्तनं कुर्मः। संस्कृतगृहं कथं भवति? संस्कृतगृहं कथं भवति? संस्कृतकार्यकर्तृत्वं कथं भवति? गृहे द्वौ माता पितरौ वृद्धौ स्तः, तस्य समीपे गन्तुमेव अस्माकं समयः न भवति। सर्वेपि सर्वगृहेषु द्वौ लिङ् लिट् इति। लिङ् लिट् इति कृते पत्नी पतिः द्वौ एव। पुत्राः बहिर्गताः, युवकाः मातापितरः बहिर्गताः, वृद्धाः तेपि अनाथाश्रमं गताः। के सन्ति? शून्यालयः। शून्यालयः तर्हि देवालयः भवति वा? अतः गृहे मातापितॄन् वृद्धान् वयं नित्यं सेवामहे। एवं सेवामहे इति गीतं सम्यक् सुसंस्कारयुक्तं गीतम् अद्य रचितवन्तः। अतः तद् रचितं वयं पालयामः, अनुभवामः। तादृशजीवनं कर्तुं वयमत्र साधनं कुर्मः। एष समयः साधनार्थः सार्थकः क्रियताम्, पुनर्लभ्यः सदवकाशः वृथा न क्रियताम्, वृथा न क्रियताम्। मध्याह्नः अभवत् इति न चिन्तयन्तु, एषः सूर्योदयसमयः। प्रतिदिनं गृहे चेत् कार्यं नास्ति तर्हि रविवासरः चेत् अहम् 8वादनपर्यन्तं 9वादनपर्यन्तं स्वपि रात्रौ बहु सर्वत्र गत्वा अटित्वा अर्धरात्रिपर्यन्तम् अर्धरात्रपर्यन्तम् अहं गत्वा आगतवान्। अतः अद्य 8वादने अहम् उत्तिष्ठामि। कथं गृहं भवति? द्वितीयदिनकार्यक्रमाः कथं भवन्ति? अतः वयं सर्वदापि सुप्रभातम् उषोदयवेला इति चिन्तयित्वा निरन्तरम् उत्साहेन तिष्ठामः। निद्रा अपर्याप्ता, कदाचित् अपर्याप्ता, ममापि अपर्याप्ता निद्रा। मध्याह्ने भोजनकालपर्यन्तं सुष्ठु सुखं निद्रां कृतवान्, किन्तु मम ज्ञानम् आगतम्, अरे अहम् अकार्यं करोमि तर्हि मम कथं क्रिया भवति, प्रक्रिया भवति। मां सर्वे उत्थापितवन्तः, महोदय भोजनं न करोति वा, कार्यालयं न गच्छति वा, अत्र साधनस्थानं वर्तते इति मां प्रबोधितवन्तः। अहं सद्यः किञ्चित् मम नेत्रे उन्मील्य मुखं क्षालयित्वा अहं पुनः शुद्धः जातः। इदानीम् अबद्धं वदामि वा सुबद्धं वदामि वा, भवन्तः एव प्रमाणम्। अतः एतादृशं गृहे निरन्तरं यथा मातापितृवृद्धसेवा न क्रियते तद् गृहं न भवति। यदि मातापितरौ न स्तः तर्हि वयमेव मातापितरौ
पितरौ भूत्वा पुत्रान् सम्पादयामः। एकं पुत्रं सम्पादयामः तर्हि सेवा न भवति, पुत्रद्वयं सम्पादयामः। पुत्रद्वयं चेत् एकः व्यापारार्थं गच्छति, अन्यः अव्यापारार्थं गच्छति, पुत्रत्रयं सम्पादयामः। एवं चत्वारः पञ्च गृहस्थाः भवामः वयम्, अरण्यस्थाः सर्वेपि ब्रह्मचारिणः सर्वेपि भवन्ति। तर्हि कथं? सर्वेपि ब्रह्मचारिणः भोजनं कुर्युः एकत्र गृहे। अतः गृहस्थजीवनं साधनीयं, ब्रह्मचारी जीवनं स्वयं भवति, सन्यासी जीवनं स्वयं भवति। इदानीं सर्वेपि एका बालिका मां प्रति पृष्टवती, महोदय अहं जन्मतः सन्यासं कर्तुम् इच्छामि, कृपया मम सन्यासजीवन अवकाशं कल्पयतु महोदय इति मां प्रातः उक्तवती एका बालिका। तर्हि परश्वः वदामि इति अहम् उक्तवान्, अद्य नास्मि ग्रामे, परश्वः वदामि। नाम एवं रीत्या कुहना वैराग्यं प्राप्नुवन्ति, धर्मेण वैराग्यं प्राप्तव्यं, गृहं दृष्ट्वा वैराग्यं, मातापितृवचनं श्रुत्वा वैराग्यं, सर्वं कार्यं कुर्मः, कृषिं न कुर्मः, व्यवसायक्षेत्रं न गच्छामः, पौरोहित्यं न कुर्मः, गोपालनं न कुर्मः, किमपि न कुर्मः। किं गोपालकस्य भाषा संस्कृतभाषा भवितुं नार्हति वा? अथवा यः रिक्षा चालकः अस्ति तस्य भाषा संस्कृतभाषा भवितुं नार्हति वा? तस्य प्रोत्साहः न भवतु वा? एवं चिन्तनं कृत्वा वयं संस्कारयुक्तं ग्रामं वयमपि आचरामः। अतः गृहं पवित्रं प्रथमं कृत्वा अनन्तरं ग्राममपि कुर्मः। एष संवत्सरः अस्माकं राष्ट्रीय स्वयंसेवक संघस्य उद्भव शतजयन्ती संवत्सरः। तत्र अस्माकं संस्कृतभारतीजनानां किं कार्यं वर्तते? किं कार्यं वर्तते इत्युक्ते गृहाणि सर्वाणि संस्कृतगृहाणि कर्तव्यानि, सर्वाणि कर्तुं न शक्यते। शतवर्षाणि इति कृत्वा एकैकः कार्यकर्ता मम शतगृहसंस्कारकार्यं वर्तते। प्रतिदिनम् एकैकं गृहं गत्वा तत्र शतदिनानि शतगृहं गत्वा किं किं कर्तव्यमिति वयं सर्वेपि वयं प्राथमिकसूत्राणि वयं कुर्मः। गृहे तिष्ठन्तु, एको वा गृहे भवेत्, सेवार्थं भवेत्, अतिथीनां पूजनार्थमपि भवेत् गृहं नाम इति वयं प्रचारयामः। गृहे देवता भवेत् इति प्रचारं कुर्मः, गृहे तुलसी भवेत् इति प्रचारं कुर्मः, गृहे तिलकं धारयेत्, कोऽपि तिलकं न धारयेत्, सर्वेपि अत्र लगनीयानि स्थापयन्ति, किन्तु लगाना है किन्तु कुंकुम स्थापना नहीं है। ऐसा एकम् एवं एतादृशं वृत्तं भवति। अतः तादृशम् असद्वृत्तं न भवेत्, अस्माकं सुवृत्तम् अस्माकं भवेत् इति एवम् उक्त्वा अहम् अधिकं वदामि। तर्हि न शृणुमः इति धैर्येण भवन्तः वदन्तु, तादृशं धैर्यम् आवश्यकं। शृणुमः इत्युक्ते मया समापनीयम्, अतः समापयामि। इदं संस्कृति सुमकदम्बम्, इदं संस्कृत शुभ कुटुम्बम्, इदं संस्कृति सुमकदम्बम्, इदं संस्कृत शुभ कुटुम्बम्, इदं सुसमन्वय सुकन्दम्, इदं सम्यक् न श्रूयते तर्हि अहं मन्दं उक्तवान्, भवन्तः मन्दमेव वदन्तु, चिन्ता नास्ति। अतः प्रयत्नमपि मन्दं कुर्वन्तु, वेगेन कर्तव्यमिति कृत्वा पुनः असत् वचनं न कुर्वन्तु। इदं सुसमन्वय सुकन्दम्, इदं संस्कृत सुजन वृन्दम्, इदं संस्कृति सुमकदम्बम्, इदं संस्कृत शुभ कुटुम्बम्, इदं सुसमन्वय सुकन्दम्,
इदं संस्कृत सुजन बृंदम मम वचने अनावश्यकतया तकारस्य दीर्घः जातः अतः भवन्तः अत्र दीर्घं न कुर्वन्तु इदं संस्कृत सुजन बृंदम इदं संस्कृति सुसम इदं संस्कृति इदानीं वृद्धत्वे एकं उपनेत्राभावे एकं दोषं प्राप्नोमि इदं इदं संस्कृति सुमकदम्बम् इदं संस्कृत शुभ कुटुम्बम् इदं सुसमन्वय सुगन्धम् इदं संस्कृत सुजन बृंदम् सरलं नास्ति गीतम् अतः न पठामः असरलमेव साधनीयं सरलं साधनीयं किं भवति अतः असरलं साधयामः जयतु भारतमेतदखिलम् जयतु विश्वगुरु नितान्तम् जयतु विश्वगुरु प्रबुद्धम् जयतु संस्कृत महालंबम् जयतु सफलं कर्म सबलम् सत्यमेव सदाभिवाच्यम् गृहेऽपि सत्यं बहिरेव सत्यं न गृहेऽपि सत्यं वक्तव्यमित्यर्थः अस्माकं गृहे एतत् सत्यमेव सदाभिवाच्यम् धर्मकार्यं न सुकार्यम् स्नेहभावं शुभं धृत्वा सुसंघटनं साधयामः संघटनं साधयामः इदं किं भवति इदं संस्कृति संस्कृति अनन्तरं किमुक्तं श्रुतं वा न श्रुतं वा वक्तुः ममैव विस्मरणं भवति भवतां कथं भवति इदं संस्कृति सुमकदम्बम् इदं संस्कृत शुभ कुटुम्बम् अत्र प्रातरेव उत्थानं भवति गृहेऽपि प्रातरेव उत्थानं भवेत् प्रातरेव प्रबुद्धा स्मः स्नानसन्ध्यादिकं कुर्मः आदिशब्देन देवता पूजा अपि भवति अतः प्रातरेव प्रबुद्धा स्मः स्नानसन्ध्यादिकं कुर्मः पठन पाठनमेकलक्ष्यम् गृहे पठनं न भवति पाठनं न भवति इति नूतन गृहाणि स्वीकुर्वन्ति वयं गृहे एव पठामः गृहे एव पाठयामः गृहमेव अस्माकं शिक्षणकेन्द्रं भवति पठन पाठनमेकलक्ष्यम् कृतिं भागवतीं हि कुर्मः अस्माकं कृतिः भागवती कृतिः भगवत् संबंधिनी कृतिः भागवत संबंधिनी कृतिः निरन्तरम् अस्माकं भवतु इदं संस्कृत इदं संस्कृति सुमकदम्बम् इदं संस्कृत शुभ कुटुम्बम् गुरुर्माता सदा प्रथमा पिता त्राता तथा पोष्टा माता पितृविषये सर्वेपि
अश्रद्धम् अश्रद्धां कुर्मः किन्तु गुरुर्ब्रह्मा इति वदामः ब्रह्मा नाम का भवति महता एव सृजति इति कृत्वा गुरु विष्णुः पाति विष्णुः रक्षति अतः गुरुर्विष्णुः इत्युक्ते पिता एव गुरुर्माता सदा प्रथमा पिता त्राता तथा पोष्टा एतदतिरिच्य गुरुर्धर्मे सदाचारे सुप्रबोधेय आचार्यः अतः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्माता सदा प्रथमा पिता त्राता तथा पोष्टा गुरुर्धर्मे सदाचारे सुप्रबोधेय आचार्यः इदं संस्कृति सुमकदम्बम् इदं संस्कृत शुभ कुटुंबम् गृहे दीपः सदा धार्यः परस्परमादर्शभूतः गृहे दीपः नास्ति ध्वनिदीपोऽपि नास्ति चिन्ता नास्ति वयं तु बलदीपं दर्शयामः यदि सामान्य दीपः नास्ति गृहे दीपः सदा धार्यः मैकु विनापि एतादृशं ध्वनिं कुर्वन्ति वा भाषणं कुर्वन्ति वा गृहे दीपः सदा धार्यः परस्परमादर्शरूपः मम आदर्शः मम माता मम आदर्शः मम पुत्रः मम आदर्शः मम पुत्री मम आदर्शः दृष्ट्वा परस्परं साधनं कुर्मः गृहे प्रेम सुस्नेहाभिपूर्णः तत्त्वदर्शन सुसिद्धार्थः अतः एतादृशं गृहं कुर्मः अभवत् अत्र आगमनानन्तरमेव कृतमिति कृत्वा किञ्चित् कष्टं भवति वेदशास्त्र पुराण दर्शन सदाचार हितास्पदं नः कुटुंबम् इत्यर्थः वेदशास्त्र पुराण दर्शन सदाचार हितास्पदं नः सुसंभाषणशील संपदम् एक गेहं गुरुकुलं नः अस्माकं गृहमेव गुरुकुलमिति प्रथमं यदि न चिन्तयामः वयम् अस्माकं गृहं गुरुकुलं न कुर्मः बहिर्गुरुकुलेपि वयं जीवनं कर्तुं न शक्नुमः गृहं यदा गुरुकुलं भवति तदा बहिरपि सर्वं गुरुकुलं भवति अतः वेदशास्त्रपुराणादिकं सर्वं बहिः प्रकटनीयं न गृहे सर्वेपि एका वेदं पठेत् अथवा शास्त्रं पठेत् पुराणं पठेत् इतिहासं पठेत् पाठयेत् श्रावयेत् शृणुयात् एतादृशं गृहं कुर्मः संस्कृत अध्ययनम् अन्यथा कथं भवति वेदशास्त्र पुराण दर्शन सदाचार हितास्पदं नः सुसंभाषणशील संपदम् एकगेहं गुरुकुलं नः एकगेहं गुरुकुलं नः
यद्यपि समयः अभवत् पूर्णं करोतु। अतः अत्रापि नास्ति। हरि ओम्। बहिर्दीपः आगतः, अन्तर्दीपोऽपि ज्वलनीयो वा न वा? के अन्तर्दीपः न ज्वलति, तत्र किं कर्तव्यं? प्रतिदिनं गृहस्य अन्तर्दीपज्वलनं कृत्वा बहिर्दीपज्वलनमपि कर्तव्यं, ज्ञानदीपम्। अतः वृद्धवचनं सदा शृणुमः। गृहे सर्वैरपि एतत् कार्यं न विस्मरन्तु। वृद्धवचनं सदा शृणुमः। प्राचीनम् अपथ्यम् इति न चिन्तयन्तु, प्राचीनमेव पथ्यम् इति चिन्तयन्तु। वृद्ध तदा एव सनातनधर्मः इति भवति, नो चेत् असनातनधर्मः भवति। वृद्धवचनं सदा शृणुमः। नित्यनमनं नो गृहमिदम्। विनयः गृहे सर्वत्र भवेत्। गृहे युद्धानि न भवेयुः, परस्परं युद्धानि न भवेयुः। गृहे पठनं गृहे ज्ञानं, सुसंस्कृतगृहं सुसंस्कृतिमत् गृहम् अत्र नष्टं। सुसंस्कृतिगृहसाधनं नः। संस्कृतगृहसाधनं नः। इत्येवं वयं चिन्तयन्तः इदं संस्कृति सुमकदम्बम्, इदं संस्कृतशुभकुटुम्बम्, इदं सुसमन्वयसुगन्धम्, इदं संस्कृतसुजनवृन्दम्,